संदेश चौधरी. माझं वयोगट 5 ते 8. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अर्थात पंचदशोऽध्यायः. श्री भगवानुवाच पूर्वमूलमदशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्. अधोचोर्ध्वं प्रसृता तस्य शाखा गुणप्रवृद्धा विशत्प्रवालाः. अधस्य मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा. अश्वत्थमेन सुविरूढमूलम् असंगशस्त्रेण रूढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः. तमेव चाद्यं पुरुषं प्रपद्ये ततः प्रवृत्तिः पुराणी. निर्माणमोहाञ्जितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामाः. द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञा गच्छन्तः मूढाः पदमव्यन्तं. धन्यवादः.